सुन्दरकाण्ड पञ्चदशः सर्गः सीतोपलम्भः। सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वां तामन्ववैक्षत सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतां सर्वतः समलङ्कृतां तां सनन्दनसङ्काशां मृगपक्षिभिरावृतां हर्म्यप्रासादसंवादां कोकिलाकुलनिस्वनां काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभितां बह्वासनकथोपेतां बहुभूमिगृहायतां सर्वतृकुसुमैरम्यां फलवद्भिश्च पादपैः पुष्पितानमशोकानां श्रिया सूर्योदयप्रभाम् प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत निष्पत्रशाखां विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिः शतशश्चित्रैः पुष्पावतंसकैः आमूलपुष्पनिचितैरशोकैः शोकनाशनैः पुष्पभारातिभारैश्चास्पृशद्भिरिव मेदिनीं कर्णिकारैः कुसुमितैः किंशुकैश्चासु पुष्पितैः सदेशः प्रभया तेषां प्रदीप्त इव सर्वतः पुन्नागाः सप्तपर्णाश्चाचम्पकोद्दालकास्तथा विवृद्धमूला बहवः शोभन्ते स्मासु पुष्पिताः शातकुम्भनिभाः केचिदग्निशिखोपमाः नीलाञ्जननिभाः केचित्तत्राशोकः सहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतं द्वितीयामिव चाकाशं पुष्पज्योतिर्गणायुतं पुष्परत्नाशतैश्चित्रं पञ्चमं सागरं यथा सर्वत्र पुष्पैर्निचितं पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहं पुण्यगन्धं मनोहरं शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः सददर्शाविदूरस्थं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डरं प्रवालाकृतसोपानं तप्तकाञ्चनवेदिकं मुष्णन्तमिव चक्षुंषि द्योतमानमिव श्रिया विमलं विमलं प्रांशुभावत्वादुल्लिखन्तमिवाम्बरं ततो मलिनसंवीतां राक्षसेभिः समावृताम् उपवासकृशां दीनां निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलां मन्दं प्रख्यायमानेन रूपेणारुचिरप्रभां पीनद्दां धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीतां क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्कारां विपद्मामिव पद्मिनीं व्रीडितां दुःखसन्तप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णामुखीं दीनां कृशामनशनेन च शोकध्यानपरां दीनां नित्यं दुःखपरायणां प्रियं जनमपश्यन्तीं राक्षसीगणं स्वगणेन मृगीं हीनां स्वगणाभिवृतामिव नीलनागाभयावेण्या जघनं गतयैकया नीलया निरदापाये वनराज्यामहीमिव सुखार्हां दुःखसन्तप्तां व्यसनानामकोविदां तां समीक्षा विशालाक्षीम् अधिकं मलिनां कृशां तर्कयामास सीतेति कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृश्य
दृष्ट्वा वै तथा रूपेयमङ्गना पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्वन्तीं प्रभया देवीं सर्वावितिमिरादिशः तां नीलकेशिं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठिताम् सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव शोकजालेन महता विततेन न राजतीं संसक्तां धूमजालेन शिखामिव विभावसोः तां स्मृतिमिव संदिग्धां वृद्धिं निपतितामिव विहतामिव च श्रद्धामाशां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिं निपतितामिव रामोपरोधव्यथितां रक्षोहरणकर्षिताम् अबलां मृगशावाक्षीं वीक्षमाणां समन्ततः बाष्पाम्बोपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा वदनेन प्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्काधरां दीनामण्डनार्हाममण्डितां प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां तस्या सन्दिदिः बुद्धि मुहुर्सीतां निरीक्षतु आम्नाया नाम योगेन विद्यां प्रशिथिलामिव दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां संस्कारेण यथा हीनां वाचमर्थान्तरां गतां तां समीक्षा विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोऽन्वकीर्तयत् तान्याभरणजालानि गात्रशोभीन्यलक्षयत् सुकृतौ कर्णवेष्टौ चाश्वदंष्टौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्ता त्वात् तथा संस्थानवन्ति च तान्येवैतानि मन्येऽहं यानि रामोऽन्वकीर्तयेत् तत्र यान्यावहीनानि तान्यहं नोपलक्षये यान्यास्यानावहीनानि तानि मानि न संशयः पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभम् उत्तरीयं नगासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि विचित्राणि दृष्टानि धरणीतले अनयैवापविद्धानि स्वनवन्ति महान्ति च इदं चिरगृहीतत्वाद्वसनं क्लिष्टवत्तरं तथापि नूनं तद्वर्णं तथा श्रीमद्यथेतरत् इयं कनकवर्णाङ्गी रामस्या महिषी प्रिया प्रनष्टापि सती यास्या मनसो न प्रणश्यति इयं सा यत्कृते रामश्चतुर्भिः परितप्यते कारुण्येन नृशंस्येन शोकेन मदनेन च स्त्रीप्रनष्टेति कारुण्यादाश्रितेत्यानृशंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपं अङ्गप्रत्यङ्गसौष्ठवं रामस्य च यथा रूपं तस्येयामसि ते क्षण अस्या देव्या मनस्तस्मिंस्तस्य चास्यां प्रतिष्ठितं तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामो हीनो यदनया प्रभुः धारयात्यात्मनो देहं न शोकेनावसीदति एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशशंसं च तं प्रभुम् ॐ तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सीतोपलम्भो नाम 15 सर्गः अथ 16 सर्गः हनुमत्परितापः
प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरोऽभवत् समुहूर्तमिव ध्यात्वा बाष्पपर्याकुलेक्षणः सीतामाश्रित्य तेजस्वी हनुमान् विललापः मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यर्थं क्षुभ्यते देवी गङ्गे वा जलदागमे तुल्यशीलावयो वृत्तां तुल्याभिजनलक्षणां राघवोर्हति वैदेहीं तं चेयामसि ते क्षण तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत् अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः विराधश्च हतः संख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणैव शम्बरः 14,000 रक्षसां भीमकर्मणां निहतानि जनस्ताने शरैरग्निशिखोपमैः खरश्च निहतः संख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजा रामेणाविदितात्मना ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतं सागरश्च मया क्रान्तः श्रीमन्नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्याः कृते जगच्छापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् इयं सा धर्मशीलस्य मैथिलस्य महात्मनः सुता जनकराजस्य सीता भर्तृदृढव्रता उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणोनिभैकीर्णा शुभैकेदारपांशुभिः विक्रान्तस्यार्यशीलस्य संयुगेष्वानिवर्तिनः स्नुषा दशरथस्येषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य रामस्याविदितात्मनः यं साधयिता भार्या राक्षसी वशमागतः सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनं सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता या परां भजते प्रीतिं वनेऽपि भवने यथा सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी सहते यातनामेतामनर्थानामभागिनी इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघवः रावणेन प्रमथितां प्रपामिव पिपासितः अस्या नूनं पुनर्लाभाद् राघवः प्रीतिमेष्यति राजा राज्यात् परिभ्रष्टः पुनः प्राप्येव मेदिनीं कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयात्यात्मनो देहं तत्समागमकाङ्क्षिणी नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमम् एकस्ता हृदया नूनं राममेवानुपश्यति भर्ता नामापरं नार्या भूषणं भूषणादपि येषा विरहिता तेन भूषणार्हा न शोभते दुष्करं कुरुते रामो हीनो यदनया प्रभुः धारयात्यात्मनो देहं न दुःखेनावसीदति इमामसितकेशान्तां शतपत्रनिभेक्षणां सुखार्हां दुःखितं दृष्ट्वा ममापि व्यथितं मनः क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्यां सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा व्यसनपरम्परयाति पीड्यमाना
सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः हिमव्यपायेन च शीतरश्मिभ्युत्थितो नैकः सहस्ररश्मिः इत्येवमर्थं कपिरन्ववेक्षते वीक्षसीतेयमित्येव निविष्टबुद्धिः संश्रित्य तस्मिन्निशसादवृक्षे बलिहरीणां वृषभरस्तरस्वी ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमत्परितापो नाम षोडशः सर्गः अथ 17 सर्गः। ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं प्रजगामानभश्चन्द्रो हंसो नीलमिवोदकं साचिव्यामिव कुर्वन् प्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः सीतैः सिषेवे पवनात्मजं सददर्शा ततः सीतां पूर्णचन्द्रनिभाननां शोकभारैरिव न्यस्तां भार्यैर्नावामिवाम्भसि दिदृक्षमाणो वैदेहीं हनुमान् पवनात्मजः सददर्शा विदूरस्था राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णां च कर्णप्रावरणां तथा अकर्णां शङ्कुकर्णां च मस्तकोच्छ्वासनासिकाम् अतिकायोत्तमाङ्गीं च तनोदीर्घाशिरोधरां ध्वस्तकेशिं तथा केशिं केशकम्बलधारिणीं लम्बकर्णां ललाटां च लम्बोदरपयोधरां लम्बोष्ठीं चुबुकोष्ठीं च लम्बास्यां लम्बजानुकां ह्रस्वां दीर्घां तथा कुब्जां विकटां वामनां तथा करालां भुग्नुव वक्त्रां च पिङ्गाक्षीं विकृताननां विकृताः पिङ्गलाः कालीः क्रोधनाः कलहप्रियाः कालाया समहाशोलाकूटमुद्गरधारिणीः वराहा मृगशार्दूला महिषा च शिवामुखीः गजोष्ट्रा हयपादैश्च निखाता शिरसोपराः एकहस्तैकपादाश्च खरकर्ण्यश्वकर्णिकाः गोकर्णी हर्षितः कर्णीश्च हरिकर्णीस्तथा पराः अनासा अतिनासाश्च तिर्यङ्नासा विनाशिकाः गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः हस्तिपादा महापादा गोपादः पादचूलिकाः अतिमात्रा शिरोग्रीवा अतिमात्रा कुचोदरीः अतिमात्रान्यनेत्राश्च दीर्घा जिह्वानखास्तथा अजामुखीर्हस्तिमुखीर्गोमुखी सुकरीमुखीः हयोष्ट्राखरवक्त्राश्च राक्षसी घोरदर्शनाः शूलमुद्गरहस्ताश्च क्रोधनाकलहप्रियाः कराला धूम्रकेशिश्च राक्षसीर्विकृताननाः पिबन्ति सततं पानं सदा मांससुरप्रियाः मांसशोणितदिग्धाङ्गीं मांसशोणितभोजनाः ताददर्शा कपिश्रेष्ठो रोमहर्षणदर्शनाः स्कन्दवन्तमुपासीनाः परिवार्या वनस्पतिं तस्याधस्ताश्च तां देवीं राजपुत्रीमनिन्दितां लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजां निष्प्रभां शोकसन्तप्तां मलसङ्कुलमर्धजां क्षीणपुण्यां च्युतां भूमौ तारां निपतितामिव चारित्र्याव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां भूषणैरुत्तमैर्हीनां भर्तृवत्सल्यभूषणां राक्षसाधीपसमृद्धां बिन्धुभिश्च विनाकृतां वियूधां सिंह समृद्धां बद्धां गजवधूमिव चन्द्रशेखां पयोधान्ते शारदाभ्रैरिव वृतां क्लिष्टारूपासंस्पर्शादयुक्तामिव वल्लकीं सीतां भर्तृवशे युक्तामुक्तां राक्षसीवशे अशोकवनिका मध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं ददर्श हनुमान् देवीं
कुसुमं लतामकुसुममिव सामलेना च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणाली पङ्कदिग्देवा विभाति न विभाति च मलिनेन च वस्त्रेण परिक्लिष्टेन भामिनीं संवृतां मृगशाभाक्षीं ददर्श हनुमान् कपिः तां देवीं दीनवदनामदीनां भर्तृतेजसा रक्षितां स्वेन शीलेन सीतामसितलोचनां तां दृष्ट्वा हनुमान् सीतां मृगशावनिभेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां सुतं समन्ततः दहन्तीमिव निःश्वासैर्वृक्षान् पल्लवधारिणः सङ्घातामिव शोकानां दुःखस्योर्मिमिवोत्थितां तां क्षमां सुविभक्ताङ्गीं विनाभरणशोभितां प्रहर्षामतुलं लेभे मारुतिः प्रेक्ष्य मैथिलीं हर्षजानी च सोऽश्रूणीतां दृष्ट्वा मदिरेक्षणां मुमोचा हनुमांस्तत्रा नमश्चक्रे च राघवं नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टो हनुमान् संवृतोऽभवत्। ओं तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे राक्षसी परिवारो नाम सप्तदशोत्सर्गः। अथ 18 सर्गः रावणागमनं तथा विप्रेक्ष्यमाणस्य वनं पुष्पितपादपं विचिन्वतश्च वैदेहीं किञ्चिच्छेषानिशाभवत् षडङ्गा वेदविदुषां क्रतुप्रवरयाजिनां शुश्रावा ब्रह्मघोषांशा विरात्रे ब्रह्मराक्षसाम् अथ मङ्गलवादित्रैः शब्दैः श्रोतमनोहरैः प्राबुध्यत महाबाहुर्दशग्रीवो महाबलः विबुध्यतो यथा कालं राक्षसेन्द्रः प्रतापवान् स्रस्तमाल्याम्बरधरो वैदेहीमन्वचिन्तयत् भृशं नियुक्तस्तस्यां च मदनेनामधोत्कटः न सा तं राक्षसः कामं शशाकात्मनि गूहितुं स सर्वाभरणैर्युक्तो बिभ्रच्छ्रियमनुत्तमं तां नगैर्बहुभिर्जुष्टां सर्वपुष्पफलोपगैः वृतां पुष्परणीभिश्च नानापुष्पोपशोभितां सदा मदैश्च विहगैः विचित्रां परमाद्भुतैः ईहामृगैश्च विविधैः जुष्टां दृष्टिमनोहरैः वेतिः सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणाः नानामृगगणाकीर्णां फलैः प्रपतितैर्वृताम् अशोकवनिकामेवा प्राविशत् सन्ततद्रुमाम् अङ्गनाः शतमात्रं तु तं वज्रं तमनुव्रजन् महेन्द्रामिव पौलस्त्यं देवगन्धर्वयोषितः दीपिकाः काञ्चनीकाश्चिज्जगृहुस्तत्रयोषितः वालव्यजनहस्ताश्च तालावृन्तानि चापराः काञ्चनैरपि भृङ्गैर्जह्रुः सलिलमग्रतः मण्डलाग्राभृसीश्चैव गृह्यान्याः पृष्ठतो युयुः काचिद्रत्नमयीं स्थालिं पूर्णां पानस्य भामिनी दक्षिणेनैव तदा जग्राहपाणिना राजहंसप्रतीकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ निद्रामदपरीताक्ष्यो रावणस्योत्तमाः स्त्रियः अनुजग्मुः पतिं वीरं घनं विद्युल्लता इव व्याविद्धाहारकेयोराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदावदनास्तथा घूर्णन्त्यो मदशेषेण निद्रया चाशुभाननाः स्वेदक्लिष्टाङ्गकुसुमाः समाल्याकुलमूर्धजाः प्रयान्तं नैऋतपतिं नार्यो मदितलोचनाः बहुमानाच्च कामाच्छा प्रिया भार्यास्तमन्वयः स च कामपराधीनः पतिस्तां साम्बः बलः सीतासक्तमनामन्दो मदाञ्चितगतिर्भुवौ ततः काञ्चीनिनादं च नूपुराणां च निस्वनं शुश्रावा परमस्त्रीणां स कपिर्मारुतात्मजः तं च
बलपौरुषं द्वारदेशामनुप्राप्तं ददर्शा हनुमान् कपिः दीपिकाभिरनेकाभिः समन्तादावभासितं गन्धतैलावसिक्ताभिर्ध्रियमाणाभिरग्रतः कामदर्पामदैर्युक्तं जिह्मतां रायते क्षणं समक्षामिव कन्दर्पं पविद्धशरासनं मथितामृतघेना फेनाभामरजो मथितामृतफेनाभामरजो वस्त्रमुत्तमं सलीलामनुकर्षन्तं विमुक्तं सक्तमङ्गदे तं पत्रविटपे लीनः पत्रपुष्पघनावृतः समीपामुपसङ्क्रान्तं निध्यातुमुपचक्रमे अवेक्ष्यमाणस्तु ततो ददर्शा कपिकुञ्जरः रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महायशाः तन्मृगद्विजसङ्घुष्टं प्रविष्टः परमदावनं क्षीपो विचित्राभरणं शङ्कुकर्णो महाबलः तेनाविश्रवसः पुत्रः सदृष्टो राक्षसाधिपः व्रतः परमनारीभिस्ताराभिरिव चन्द्रमाः तं ददर्शा महातेजास्तेजोवन्तं महाकपिः रावणोऽयं महाबाहोरिति सञ्चिन्त्य वानरः सोऽयमेवापुराशेते पुरमध्ये गृहोत्तमे अवप्लुतो महातेजा हनुमन्मारुतात्मजः स तथाप्युग्रतेजाः सन्निर्धूतस्य तेजसा पत्रगुल्मान्तरे सक्तो हनुमान् संवृतोऽभवत् स तामसीतः केशान्तां शुश्रोणीं संहतस्तनीं दिदृक्षोरसितापाङ्गामुपावर्तत रावणः। ॐ तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे रावणागमनं नाम 18 सर्गः।